निग्रवधमा तुमजासि ग्रवधम्मा अम्बेयं विगिम्बालिकै नमान्धयदिगस्य न सहसस्य स्वकः सुभद्रिकान्तां पीठवासनिम्बा गणेशाम्बिकाभ्यां नमः ध्यानं पुष्पवासनं समर्पयामि पादयो वाद्यं हस्तयो अर्घ्यं मुखे आचमनीयं सर्वाङ्गे सुस्नानीयं जलं समर्पयामि पञ्चामृतं मया नीतं पयोदधिगतं मधु सर्कराजसमायुक्तं स्नानार्थं प्रतिगृह्यतां पञ्चास्नानान्ते शुद्धोदकस्नानं समर्पयामि सुवासुवासा प्रवीर आगासौ श्रेयान् भवति जायमानः तं धीरासकवयो नयन्ति स्वाद्यो मनसा देवयन्तावस्थान्ते आचमनीयं यज्ञोपवीतं परमं पवित्रं प्रजापतेर्य सहजं पुरस्तादायुष्यमग्रं प्रतिमं च शुभ्रं यज्ञोपवीतं बलमस्तु तेजाय यज्ञोपवीतान्ते आचमनीयं गन्धद्वारां दुरादरसां नित्यपुष्टाङ्गरेषिणीम् ईश्वरीं सर्वभूतानां तामिहो भवे श्रियं गन्धानुलेपनं समर्पयामि अक्षरेश पूजयामि पुष्पे अलङ्करोमि ध्रुवान् पुरान् स्वरितान् मृतान् मङ्गलप्रदान् आनीतास्तव पूजार्थं गृहाणः परमेश्वरौ माल्यादीनि सुगन्धीनि मालत्यादीनि वै प्रभो मया हितानि पुष्पाणि पूजार्थं प्रतिगृह्यतां पुष्पमालिकां समर्पयामि सिन्दूरिव प्राध्वनेषु घनासो वादप्रमियः पदयन्ति जिह्वाः घृतस्य धारा अरुगौ नपाजि काष्ठाभिन्दन्नूर्मिभिः पिन्नमानः सौभाग्यद्रव्यं समर्पयामि सुगन्धिविलेपनं समर्पयामि धूपमाग्रापयामि प्रदक्षदीपं दर्शयामि हस्तप्रक्षालनं नैवेद्यं नाभ्या आसीदन्तरिक्षगं शिष्णोर्द्योः समवर्ततावद्भ्यां भूमिर्दिशः श्रोत्रा तथा लोकान् कल्पयन्ना नैवेद्यं निवेदयामि निवेद्यान्ते आचमनीयम् ॐ प्राणाय स्वाहा पानाय स्वाहा व्यानाय